सर्वेभ्यः नमो नमः। मम नाम हेमंता अस्ति। अहम् अष्टमी कक्षाया छात्रा अस्मि। अहम् भवतां समक्षे भगवद्गीतां गायामि। ध्यायतो विषयान् पुंसः संगस्तेषूपजायते, संगात् संजायते कामा, कामात् क्रोधोऽभिजायते, क्रोधात् भवति सम्मोहा, सम्मोहात् स्मृति विभ्रमा, स्मृति भंसादे बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। राग द्वेष विहूतेस्तु विषयानिन्द्रियश्चरन् आत्मवश्यर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते, प्रसन्न चेतसोयाशु बुद्धि पर्यवतिष्ठते। नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना, न चाभावे यतः शान्तिर् अशान्तस्य कुतः सुखम्। आपूर्यमाणम् अचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वद् तद्वद् कामायं प्रविशन्ति सर्वे। स शान्तिमाप्नोति न कामकामी, स शान्तिमाप्नोति न कामकामी, स शान्तिमाप्नोति न कामकामी। धन्यवादः।